कौन कहता है बाबा सोते नहीं, कौन कहता है बाबा सोते नहीं, माँ यशोदा के जैसे सुलाते नहीं, माँ यशोदा के जैसे सुलाते नहीं, अच्युतम केशवम कृष्ण दामोदरम साई नारायणम जानकी वल्लभम, नारायणम जानकी वल्लभम, कौन कहता है बाबा नाचते नहीं, कौन कहता है बाबा नाचते नहीं, गोपियों की तरह तू नचाते नहीं, गोपियों की तरह तू नचाते नहीं, अच्युतम केशवम कृष्ण दामोदरम साई नारायणम जानकी वल्लभम, अच्युतम केशवम कृष्ण दामोदरम साई नारायणम जानकी वल्लभम। ఓం సహనాభవతు సహనౌ భునక్తు సహ వీర్యం కరవావహై తేజస్వినామధీతమస్తు మా విద్విషావహై ఓం శాంతి శాంతి శాంతిః బ్రహ్మవితా ఆప్నోతి పరం తదేషాభ్యుక్తా సత్యం జ్ఞానమనందం బ్రహ్మ యో వేద నిహితం గుహాయాం పరమే వ్యోమన్నే సోష్ణుతే సర్వాన్ కామాన్ సహ బ్రహ్మణా విపశ్చితేతి తస్మాద్వాయే తస్మాదాత్మన ఆకాశసంభూతః ఆకాశాద్వాయుః
वायोरग्निः अग्नेरापः अध्यपृथिवी पृथिव्या ओषधयः ओषधीभ्योऽन्नम् अह्नात् पुरुषः समाजेष पुरुषोऽन्नरसमयः तस्येदमेव शिरः अयं दक्षिणपक्षः अयमुत्तरपक्षः अयमात्मा इदं पुच्छं प्रतिष्ठ तदप्येट श्लोको भवति अन्नाद्वै प्रजा प्रजायन्ते याः काश्च पृथिवी गश्रिताः अथो अन्नेनैव जीवन्ति अथैनदपि यन्त्यन्ततः अन्नगुङ्गिभूतानां ज्येष्ठम् तस्मात् सर्वौषधमुच्यते सर्वं वैतेन्नमाप्नुवन्ति येन्नं ब्रह्मोपासते अन्नगुङ्गिभूतानां ज्येष्ठम् तस्मात् सर्वौषधमुच्यते अन्नाद्भूतानि जायन्ते जातान्यन्नेन वर्धन्ते अद्यतेऽत्ति च भूतानि तस्मादन्नं तदुच्यत इति तस्माद्वाये तस्मादन्नरसमयात् अन्योन्दर आत्मा प्राणमयः तेनैष पूर्णः समायेष पुरुषविध एव तस्य पुरुषविधता अन्वयं पुरुषविधः तस्य प्राण एव शिरः व्यानो दक्षिणपक्षः अपान उत्तरपक्षः आकाश आत्मा पृथिवी पुच्छं प्रतिष्ठा तदप्येट श्लोको भवति प्राणं देव अनुप्राणन्ति मनुष्या पशवश्च ये प्राणो हि भूतानामायुः तस्मात् सर्वायुषमुच्यते सर्वमेव त आयुर्यन्ति ये प्राणं ब्रह्मोपासते प्राणो हि भूतानामायुः तस्मात् सर्वायुषमुच्यत इति तस्यैष एव शरीर आत्मा यः पूर्वस्य तस्माद्वाये तस्मात् प्राणमयात् अन्योन्तर आत्मा मनोमयः तेनैष पूर्णः समाजेष पुरुषविध एव तस्य पुरुषविधता अन्वयं पुरुषविधः तस्य यजुरेव शिरः ऋग्दक्षिणपक्षः सामोत्तरपक्षः आदेश आत्मा अथर्वाङ्गिरसपुच्छं प्रतिष्ठा तदप्येट श्लोको भवति यतो वाचो निवर्तन्ते अप्राप्य मनसा सह आनन्दं ब्रह्मणो विद्वान् न बिभेति कदाचनेति तस्यैष एव शरीर आत्मा यः पूर्वस्य तस्माद्वाये तस्मान्मनोमयात् अन्योन्दर आत्मा विज्ञानमयः तेनैष पूर्णः.